श्री गणेशाय नमः। अथ श्री गणेश स्तवराजः विनियोगः। ॐ अस्य श्री गणेश स्तवराज मंत्रस्य भगवान् सदाशिव ऋषिः अनुष्टुप् छन्दः श्री महागणपतिर्देवता श्री महागणपति प्रीत्यर्थे जपे विनियोगः। विनायकैक भावना समर्चना समर्पितं प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातकृत् विजातकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं समाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकर प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिसन्दिरम् समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्नहेमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोंग थोंग थैयि थैयि शब्दतो विनायकः शशांक शेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पना निदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसंभवम् स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा विनायकैकभावना समर्चना समर्पितं प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं
न खण्डितं न खण्डितं न खण्डमण्डनं कृतम् सजातकृत् विजातकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदम् भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिसन्धिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्नहेमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्ग थोङ्ग थै थै शब्दतो विनायकः शशाङ्खशेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पना निदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवम् स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा विनायकैकभावना समर्चना समर्पितं प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतम् सजातकृत् विजातकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदम् भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकरः प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत्
अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिसन्धिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्महीमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्ग थोङ्ग थैयि थैयि शब्दतो विनायकः शशाङ्खशेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पनानिदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवम् स्वपादपद्मसेविनामपारवैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदम् समस्तविघ्नघातिनं स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा विनायकैकभावना समर्चना समर्पितम् प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितम् न खण्डितं न खण्डितं न खण्डमण्डनं कृतम् सजातकृत् विजातकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदम् भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकरः प्रभाकरश्चराचर प्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिसन्धिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्महीमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्ग थोङ्ग थैयि थैयि शब्दतो विनायकः शशाङ्खशेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम्
कलाकलापकल्पनानिदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवम् स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदम् समस्तविघ्नघातिनं स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा ताः कामनानां कथा विनायकैकभावना समर्चना समर्पितम् प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितम् न खण्डितं न खण्डितं न खण्डमण्डनं कृतम् सजातकृत् विजातकृत् स्वनिष्ठभेदवर्जितम् निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदम् भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिसन्दिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्महीमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्ग थोङ्ग थै थै शब्दतो विनायकः शशाङ्खशेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पनानिदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवम् स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदम् समस्तविघ्नघातिनं स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः
जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा विनायकैकभावना समर्चना समर्पितम् प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतम् सजातकृत् विजातकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिसन्दिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्नहेमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोंग थोंग थैयि थैयि शब्दतो विनायकः शशाङ्खशेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पना निदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवम् स्वपादपद्मसेविनामपारवैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदम् समस्तविघ्नघातिनं स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा विनायकैकभावना समर्चना समर्पितम् प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम्
यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातकृत् विजातकृत् स्वनिष्टभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकर प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिसन्दिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् स्वरत्नहेमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोंग थोंग थैयि थैयि शब्दतो विनायकः शशांक शेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पना निदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसंभवम् स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकं शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा विनायकैकभावना समर्चना समर्पितं प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं सजातकृत् विजातकृत् स्वनिष्टभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकर प्रभाकरश्चराचर
चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिसन्दिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्नहेमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्ग थोङ्ग थैयि थैयि शब्दतो विनायकः शशाङ्खशेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पना निदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवम् स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदम् समस्तविघ्नघातिनं स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा विनायकैकभावना समर्चना समर्पितं प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतम् सजातकृत् विजातकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदम् भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकर प्रभाकरश्चराचर प्रचार हेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरम् गजाननं नमो गजाननामृताब्धिसन्दिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्नहेमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोङ्ग थोङ्ग थैयि थैयि शब्दतो विनायकः शशाङ्खशेखरः प्रहस्य नृत्यति
सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पना निदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवम् स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदम् समस्तविघ्नघातिनं स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा विनायकैकभावना समर्चना समर्पितं प्रमोदकै प्रमोदकै प्रमोदमोदमोदकम् यदर्पितं सदर्पितं नवान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतम् सजातकृत् विजातकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिं ह्यनिष्क्रियम् सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम् गणाधिपत्वमष्टमूर्तरीशसूनिरीश्वरस्त्वमम्बरं च सम्बरं धनञ्जयः प्रभञ्जनः त्वमेव दीक्षितः श्रुतिर्निशाकरः प्रभाकरश्चराचर प्रचारहेतुरन्तराय शान्तिकृत् अनेकदं तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिसन्दिरम् समस्तवेदवादसत्कलाकलापमन्दिरम् महान्तराय कृत्ममूर्खमाश्रितोन्दरुं परम् शरत्महीमघण्टिका निनादनूपुरश्वनै मृदङ्गतालनादभेदसाधनानुरूपतः धिमि धिमि तथोंग थोंग थैयि थैयि शब्दतो विनायकः शशाङ्खशेखरः प्रहस्य नृत्यति सदा नमामि नायकैकनायकं विनायकम् कलाकलापकल्पना निदानमादिरूपशम् गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवम् स्वपादपद्मसेविनामपार वैभवप्रदम् भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणम् सनन्दनादिवन्दितं समस्तसिद्धसेवितम् सुरासुरौघव्यूः सदा जयप्रदं भयप्रदम् समस्तविघ्नघातिनं स्वभक्तपक्षपातिनम् कराम्बुजातकङ्कणाः पदाब्जकिङ्किणो गणो
गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्तघोरदुर्गः चिदेकविग्रहः यो भक्तिप्रवणश्चराचरगुरु स्तोत्रं गणेशाष्टकम् शुद्धः संयच्चेतसा यदि पठे नित्यं त्रिसन्ध्यां पुमान् तस्य श्रीरतुलाश्वसिद्धिसहिता श्रीशारदा सर्वदा स्यातां तत्परिचारिके किल तदा काः कामनानां कथा।